आदरणीयाः वेदक्षेत्रस्य विज्ञानक्षेत्रस्य दिग्गजाः आत्मीयाः संस्कृतबान्धवाः, अहं तु विद्वान् अपि नास्मि, किन्तु संस्कृतक्षेत्रे कार्यं करोमि, नित्यप्रवासी अस्मि। विभिन्नप्रकारकजनान् विभिन्नसंस्थाः अपि पश्यामि। सामान्यजनानां मध्ये भवामि इति कारणेन कतिचन अनुभवाः, वेदसम्बद्ध अनुभवाः, विज्ञानसम्बद्ध अनुभवाः दैनन्दिनजीवने कथं वेदाः विज्ञानं भारते दृश्यते अस्मिन् विषये किञ्चित् वक्तुम् इच्छामि। सर्वत्र ग्रामेषु प्रातः शीघ्रम् उत्तिष्ठन्ति प्राचीनजनाः। किमर्थं शीघ्रम् उत्तिष्ठन्ति? तेषाम् आहारपद्धतिः भारते उदाहरणार्थं हरिद्रा उपयोगः बहु प्रमाणेन ग्रामेषु कुर्वन्ति। आधुनिक आहारपद्धत्यां नास्ति। ग्रामीणजनाः अत्यन्तं स्वस्थाः भवन्ति। नगरस्थाः यं कमपि पश्यतु, बीपी, शुगर् इति इदानीम् अति सामान्य। हृद्रोगः सर्वत्र दृश्यते। आयुर्वेदे ऋतुचर्या, दिनचर्या इति उक्तमस्ति। तदनुगुणं ये जीवन्ति ते स्वस्था एव सन्ति। गत 5-6 वर्षपूर्वं जपान् देशस्य एकः वैज्ञानिकः नियतरूपेण उपवासकरणेन कः लाभः, इंटरमिटेंट फास्टिंग, तस्य परिणामः स्वास्थ्यस्य उपरि कः इति जपान् देशस्य वैज्ञानिकः कृतवान्। नोबेल पुरस्कारं प्राप्तवान्। अद्य एकादशी। अत्र केवलं ज्ञातुम् इच्छामि, अद्य एकादशी कारणेन अहम् उपवासं कुर्वन् अस्मि इति अस्मासु के हस्तम् उन्नयन्तु। 5-7 जनाः वयं स्मः। भारते कोटि जनाः एकादशी दिवसे उपवासं कुर्वन्ति। इदानीं तत्र वैज्ञानिकः सः नोबेल पुरस्कारं प्राप्तवान्। तदनन्तरं वयं वदामः, अरे भारते तु अति सामान्यं, सर्वे उपवासं कुर्वन्ति। बान्धवाः, अस्माकं दायित्वं, ये वयं वेदः श्रेष्ठः, ये वयं विज्ञानं श्रेष्ठम्, अस्माकं वेदेषु विज्ञानम् अस्ति इति वदामः, अन्यः कोऽपि तस्मिन् विषये अनुसन्धानं करोति, तदनन्तरं वयं वदामः अस्माकं पुस्तकेषु, अस्माकं ग्रन्थेषु, अस्माकं वेदे, उदाहरणार्थं भागवते एम्ब्रियो पुंसवनानन्तरं कथं प्रतिदिनं तस्य विकासः भवति इति कस्मिंश्चित् अध्याये सम्पूर्णं विवरणं दत्तमस्ति। एकत्र एम्ब्रियोलॉजी विषये एतावत् सर्वं वयं पठामः, किन्तु इन् प्राक्टिस्, स्व आचरणे अद्य प्रसूतिः इति या भवति, यस्य कस्यापि गृहे प्रसूतिः गृहे न भवति। इदानीं वैद्यालये एव भवति, हॉस्पिटल मध्ये एव। तत्रापि 90% सिजेरियन् एव भवति। एकत्र वयं एम्ब्रियोलॉजी विषये अस्माकं ग्रन्थेषु अस्ति इति वदामः, किन्तु आचरणे
अस्माकं तेषु ग्रन्थेषु यदस्ति तद् वयं किमर्थम् आचरणे आनेतुं न शक्नुमः। वैदेशिकाः यद् वदन्ति तदेव आचरामः। तत्रापि नार्मल डेलिवरी शून्यं, सिसेरियन् एव अस्माकं गृहेषु। बान्धवाः, बहु गभीरतया अस्माभिः किञ्चित् किमपि करणीयम्। नो चेत् अहं 25 वर्षपूर्वं विश्ववैदिकसम्मेलनम् इति बेङ्गळूरु नगरे आसीत्। एस् व्यासा तत्र आसीत्। तत्रापि अहं गतवान्। अद्य अत्र आगतवान् अस्मि। सामान्यतया ते एव विषयाः भवन्ति। उत्तमं, विषयाः ते एव, तस्य विषये एव चर्चा भवेत्, किन्तु केवलं चर्चा न। अस्यां दिशि किमपि किञ्चित् वा लघुपदं, हिमालयस्य आरोहणम् अपि लघुपदस्थापनेन एव भवति। तादृश लघुपदस्थापनं वयं स्वस्वक्षेत्रे कारयितुं शक्नुमः वा? ह्यः एक कार्यक्रमे आसं बेङ्गळूरु नगरे। एक विवाहार्थं गतवान् आसं। तत्र मुम्बै लीलावती हॉस्पिटल ख्यातनामः यः IAS अधिकारी, सः IAS त्यक्त्वा सः चिल्ड्रन् स्पेशलिस्ट अभवत्, पीडियाट्रिशियन्। सः वैद्यः मिलितवान् आसीत्। सः मां पृच्छन् आसीत्, संस्कृतभारती इति श्रुत्वा एव सः मां पृष्टवान्, महोदय, बालानां, शिशूनां स्टैमरिंग भवति, स्टैमरिंग उच्चारणे, तेषां स्टैमरिंग स्थगयितुं किमपि निवारयितुं किमपि करणीयम् इति अहं बहु प्रयासं कुर्वन् अस्मि। कोऽपि माम् उक्तवान्, संस्कृतज्ञान् पृच्छतु, भवतः परिहारः मिलति भवते इति, कृपया भवान् वदतु इति। अहं किं वदामि? अहं तादृशः विद्वान् अपि नास्मि, किन्तु अहं दृष्टवान् अस्मि। अत्रैव विजयवाटिका, विजयवाड़ा मध्ये एकः आयुर्वेदवैद्यः, सः यस्य कस्यापि स्टैमरिंग भवति तस्य कृते कतिचन श्लोकान् सूचयति। एतेषां निरन्तरं सततं भवान् उच्चारणं करोतु, भवतः स्टैमरिंग तद् निवारितं भवति। सः कुर्वन् अस्ति। प्रायः इदानीं 70 वर्षीयः। सः कुर्वन्नेव अस्ति, परिणामः अपि दृश्यते। बान्धवाः, एतादृशविषयान् वयं यदि अग्रे आनयामः, लण्डन् नगरे एक विद्यालयः अस्ति, सेंट जेम्स इंडिपेंडेंट स्कूल लण्डन्। लण्डन् स्कूल ऑफ इकोनॉमिक्स इति विश्वख्यात संस्था। तां संस्थां ये आरब्धवन्तः तेषु एव केचन जनाः मिलित्वा सेंट जेम्स इंडिपेंडेंट स्कूल आरब्धवन्तः। तस्य विद्यालयस्य विशेषः, तेषां वेबसाइट मध्ये ते वदन्ति, वी हैव मेड संस्कृत a compulsory subject because it helps students grasp mathematics, science, as well as all the Indo-European languages better, and the children are fascinated. Sanskritasya abhyasa karanena ganitam, because it is a mathematical language. It is a musical language, संगीतम। यह संस्कृतं जानाति, उदाहरणार्थं वेदोच्चारणं जानाति, सः उत्तम संगीत गायकः भवितुम् अर्हति। तस्य उच्चारण शुद्धता, केवलं वयं वेदमन्त्राणाम् अर्थं तु न जानीमः, नावगच्छामः चेदपि केवलं वेदानाम् उच्चारणं श्रुत्वा एव जनाः प्रभाविताः भवन्ति, शान्ताः भवन्ति।
हम परलीं गतवान् आसम् वैद्यनाथ मंदिरे एव सप्तदिनात्मकम् अनुष्ठानमासीत्। हम दिनद्वयं तत्र आसम्। प्रायः 250 ऋत्विजाः ते तत्र उच्चारणं कुर्वन्तः आसन्। कोऽपि होमः यज्ञम् इत्यादि। वर्षद्वयात् तस्मिन् क्षेत्रे वृष्टिः एव नासीत्। वर्षद्वयात् किन्तु सप्तदिनात्मकम् अनुष्ठानं षष्ठदिने वृष्टिः एवं धारा प्रवाह रूपेण वृष्टिः आगता। केवलं वेदानाम् उच्चारणं कोऽपि होमः साक्षात् अहं दृष्टवान्। बान्धवाः एतादृश सहस्रविषयाः सन्ति। प्रत्येकं वेदः, वेदस्य एक उपवेदः, उपवेदरूपेण आयुर्वेदः, धनुर्वेदः, स्थापत्यवेदः। तञ्जावूरु बृहदीश्वर मन्दिरं सहस्रवर्षेभ्यः नो फौण्डेशन् अट् आल्। मन्दिरस्य फौण्डेशन् एव नास्ति। सिमेण्ट् नास्ति, काङ्क्रीट् नास्ति, इंटरलॉकिंग टेक्नोलॉजी, ग्रेनाइट स्ट्रक्चर, 208 फीट हाइट। एक सहस्र वर्षे षड्वारं भूकंपनं जातं। तदनन्तरम् अपि भवनं स्थितम् अस्ति। एतादृशं ज्ञानं सर्वेषां गृहे अत्र अहं पश्यन् अस्मि। राशीनां सर्वेषां गृहे पञ्चाङ्ग पुस्तकम् अस्ति। श्वः कस्मिन् समये सूर्योदयः तिरुपतौ भवति, कोणार्के कस्मिन् समये भवति, अरुणाचले कदा भवति, गुजराते कदा भवति इति सः लिखित्वा स्थापितवान् अस्ति। 2,000 वर्षपूर्वं सूर्यसिद्धान्त ग्रन्थे कदा सूर्यग्रहणं भवति, कुत्र दृश्यते, कुत्र न दृश्यते, मेक्सिको मध्ये दृश्यते, भारते न दृश्यते इति लिखति। किन्तु विज्ञान ग्रन्थः इति अस्माकं जनाः न जानन्ति एव। बान्धवाः, अगली पीढ़ी, नेक्स्ट जनरेशन अस्मिन् विषये अग्रे आगच्छेत्। अस्माकं सर्वेषां दायित्वम् अस्ति इति एव स्मारयित्वा विरमामि। संस्कृतस्य कृते जीवन्, संस्कृतस्य कृते यजन्, आत्मानम् आहुतं मन्ये। वन्दे संस्कृतमातरं, वन्दे भारतमातरम्।